षोडशोऽध्यायः महिषासुरवधः। ध्यानम्। उद्यद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताजैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्देरविन्दस्थिताम्। ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमताम्बिकाम्। ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीचिक्षुरकोपाद्ययौ योद्धुमताम्बिकाम्। स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गन्तो यवर्षेण तो यदः। स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गन्तो यवर्षेण तो यदः। तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम्। तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारञ्चैव वाजिनाम्। चिच्छेद च धनुः सद्यो ध्वजं चातिसमुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः। चिच्छेद च धनुः सद्यो ध्वजं जातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः। सच्चिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः। सचिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः। सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान्। सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान्। तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः। तस्या खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः। चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात्। चिक्षेप च ततस्तस्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात्। दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तेन तच्च तदा नीतं शूलं स च महासुरः। दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तेन तच्च तदा नीतं शूलं स च महासुरः।